पुरुषस्य नित्यं व्रजामि शरणं मणि सर्वदा सर्वकार्येषु नास्तेषां मङ्गलम् येषामृतो भगवान् मङ्गलायतनं मणि लाभस्तेषां जयस्तेषां बुधस्तेषां पराभव येषामिन्दे वर्ष्यामो हृदयस्थो जनार्दनः आपदामपहार्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सुमुखश्चैकदन्तश्च कपिलो विजनिकः लम्बोदरश्च विकटो विग्रहराजो गणाधिपः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः वक्रतुण्डः सूर्पकर्णो हेरम्बस्कन्दपूर्वजा षोडशैतानि नामानि यपणेऽज्ञादपे विचारं वैवाये च प्रवेशनगमेत्रः संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते రెండు అక్షింతలు తీసుకోండి అందరూ కూడా అనండి శుక్లాం అందరూ అనండి శుక్లాం ఆగరా శుక్లాం అందరూ అక్షింతలు పట్టుకోండి మీరు కూడా